चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रद्धेयः अत्र समुपस्थिताः सर्वे मम मित्राणि, अद्य मुक्त आकाशगृहे मम वाचनस्य विषय दत्तवान्। साहित्यदर्पणे रसनिरूपणं यद्विषये अहं किमपि वचामि। यदि तत्र अशुद्धि अथवा दोषः भवति चेत् सर्वे क्षमां कुर्वन्तु इति मम निवेदनमस्ति। साहित्यदर्पणे 10 परिच्छेदाः सन्ति। प्रथमपरिच्छेदे काव्यप्रयोजनं काव्यलक्षणम् एतयोः विषयो वर्णीयते। द्वितीयपरिच्छेदे वाच्यपदलक्षणं तथा अभिधा लक्षणा व्यञ्जना सक्ते निरूपणं वर्तते। तृतीयपरिच्छेदे रसनिष्पत्ति रसनिरूपणं। चतुर्थपरिच्छेदे काव्यभेद ध्वनि काव्यस्य एवं गुणीभूतव्यङ्ग्य काव्यस्य विवेचनं वर्तते। पंचमे परिच्छेदे ध्वनिसिद्धान्तस्य विरोधिमतानां तर्कपूर्णखण्डनं प्रस्तूयते। षष्ठे परिच्छेदे नाट्यशास्त्रस्य विषये प्रतिपादयति। सप्तमे परिच्छेदे दोषस्य निरूपणं वर्तते, यथा श्रुतिकटु निहतार्थ ग्राम्यादि। अष्टमे परिच्छेदे गुणस्य विवेचनं वर्तते, ओज माधुर्य प्रासादादि। नवमे परिच्छेदे रीतीनां निरूपणम् अस्ति, वैदर्भी गौड़ी पांचाली आदि रीतीनां निरूपणं तत्र अस्ति। दशमे परिच्छेदे अलङ्काराणां निरूपणं वर्तते, शब्दालङ्कार अर्थालङ्कारश्च। शब्दालङ्कारः 12, अर्थालङ्कारः 70 तथा रसवद् अलङ्कार सर्वे मिलित्वा 89 अलङ्काराः सन्ति। इदानीं तृतीयपरिच्छेदे रसस्थायीभावानां निरूपणम् अहं किमपि वदामि। विभावेनानुभावेन व्यक्तसञ्चारिणा तथा रसतामेतिरत्यादि स्थायीभाव सचेतसाम्। साहित्यदर्पणे साहित्यक्षेत्रे नवरसाः भवन्ति, यथा शृङ्गार हास्य करुण रौद्र वीर भयानक विभत्सोद्भूत इत्यष्टौ शान्तस्तथा मतः। स्थायीभाव रतिहासस्य शोकस्य क्रोधोत्साहो भयं तथा जुगुप्सा विस्मयत्यष्टौ प्रोक्ता समोऽपि च निर्वेदस्थायी भावस्ति शान्तोऽपि नवमो रस। एवं प्रकारेण नवरसाः तस्य स्थायीभावाः सन्ति। अन्ये क्षेत्रे अन्यविषये साहित्यविषयं त्यक्त्वा अन्यविषये षड्रसाः एव सन्ति। षड्रसाः इत्युक्ते कटु कषाय मधुर आम्ल तिक्त लवण। ये मुखेन आस्वादनं कृत्वा तस्य अनुभवं भवति, तत् षड्रसाः भवन्ति। परन्तु मनसि आस्वादं कृत्वा यस्य अनुभवं भवति, अनुभवेन यद् रसस्य उत्पत्तिः भवति, तद् रसाः साहित्यक्षेत्रे सन्ति। विभावानुभाव व्यभिचारी संयोगात् रसनिष्पत्ति। विभाव अनुभाव एवं व्यभिचारी भावस्य संयोगात् यस्य उत्पत्ति भवति तदेव रस अस्ति। रस्यते आस्वाद्यते इति रस। आस्वादन यस्य आस्वादन भवति तदेव रस अस्ति। रस्यते अनेन इति रस। रसति रसयति वा रस। रसन रस आस्वाद। एवं प्रकारेण भिन्न भिन्न मतं तत्र दीयते। रसस्य द्वौ भेदौ, आलम्बन विभाव उद्दीपन विभाव। आलम्बन विभाव कदा भवति? आलम्बन नायकादिस्तमालम्ब्य रसोद्गमात्। नायक नायिका एकत्रीभूत्वा तस्य प्रेमस्य वार्तालापम् अथवा किमपि प्रेमस्य अनुभवं करोति
तत्र आलम्बन विभाव भवति। उद्दीपन विभावस्ते रसमुद्दीपयन्ति ते। येषां यत्र आलम्बनस्य चेष्टां कृत्वा रसस्य उत्पत्तिः भवति तत्र उद्दीपन विभाव अस्ति। रसेन विनापि काव्यं प्रयोग कर्तुं शक्यते एतादृशे अपि मतं भिन्नभिन्नं मतम् अस्ति। तत्र खण्डनं कृत्वा प्रस्तुतं क्रियते। षष्ठी परिषदे अस्ति नाट्यशास्त्रस्य विषये। नाट्यशास्त्रं बृहद् अस्ति। नाट्यशास्त्रविषये कथं तस्य प्रयोगं क्रियते तद्विषये तत् सम्यक् रूपेण अधिकदीर्घमपि अस्ति तत् षष्ठपरिषद। सप्तमी परिषदे अस्ति दोषनिरूपणं। दोषः अपि भवति। दोष इत्युक्ते तत्र न कर्तव्यम्, एतत् कार्यं न कर्तव्यम् एतद् विषये निरूपणम् अस्ति। यथा श्रुतिकटु निहतार्थ ग्राम्यादि दोषादि निरूपणं सम्यक् रूपेण तत्र दीयते। अष्टमी परिषदे अस्ति गुण। दोष भवति चेत् गुण अपि भवति। अफबल इरति फत्तवसु लाकनि, फत्तवल इरति अफवसु लाकनि, सुमै तौरगा गुण इति अफब। गुणस्य विवेचनं तत्र अस्ति। ओज प्रासाद माधुर्य इत्यादि गुणाः अपि तत्र सन्ति। नवमी परिषदे अस्ति रीति निरूपणं। वैदर्भी गौणी पांचाली इति रीतीनां वर्णनं तत्र दीयते। दशमी परिषदे अलङ्कार। अलङ्कार इत्युक्ते सुन्दरं कथं काव्यं सुन्दरं भवति। मनुष्यपि केन प्रकारेण सुन्दरं भूयते एतद् विषये अस्ति। अतः अलङ्कार प्रायः सर्वत्र अलङ्कारस्य एव प्रयोगं भवति। अतः दशमे तत्र अलङ्काराणां वर्णनम् अस्ति। 12 शब्दालङ्कार एवं 70 अर्थालङ्कार इति दशमी परिच्छेदे एतत् अस्ति। अहं तृतीयपरिच्छेदस्य रसनिरूपणं। रसे कति सन्ति तेषां स्थायी भावः के सन्ति अत्रापि वयं स्थापितम् अस्ति रसस्य विषये। तदेव अहं किञ्चित् वदामि। विभावेनानुभावेन व्यक्तः संचारिणा तथा रसतामेतिरत्यादि स्थायी भाव सचेतसां। स्थायी भाव रस कीदृशमस्ति। रस इत्युक्ते वयं मधुरं यथा भोजनं भवति तत् भोजन रस इत्युक्ते मखल अनिगी लगेगा अमर चार का खनबा महौ टेस्ट अमना कोइना पुंगिंग देगी खनबा चादविद पुंगिंग देगी खनबा एते साहित्ये एते नवरसाः सन्ति। अन्य शास्त्रे अन्य विषये तु केवल षड्रसाः एव सन्ति। कटु कषाय मधुर आम्ल तिक्त लवण। परन्तु साहित्यशास्त्रे नवरसाः सन्ति। तेषां भिन्नः अस्ति। शृङ्गार हास्य करुण रौद्र वीर भयानक विभत्सोद्भूत इत्यष्टौ शान्तस् तथा मतः। शृङ्गार रस प्रथमम् अस्ति। शृङ्गार हास्य करुण रौद्र वीर भयानक विभत्स अद्भुत अनन्तरं शान्त। वात्सल्य रस अपि यत्र कुत्र प्रयोगं भवति। वात्सल्य इति लघु लघु बालकानां बालकैः सह यत् प्रयोगं भवति अङ्गांसिंद गोइना सानबा गुम्बा करि बहुवा रससे वात्सल्य रस लई आन बदा श्रृंगार रस श्रृंगार विभावानुभाव संचारी संयोगाद रस निष्पत्ति। विभाव अनुभाव संचारी भाव इति त्रयेः मिलित्वा यस्य उत्पत्ति भवति तेषां नाम रस इति कथ्यते। रस्यते आस्वाद्यते इति रस। रस इति आस्वादन चार गणते पुंगिंदगी फावरगा खंब रसे मसी साहित्य की रस।
रस्यते आस्वाद्यते इति रस, रस्यते अनेन इति रस, रसति रसयति वा रस, रसन रस आस्वाद इति भिन्न भिन्न मतानाम् अत्र वर्णनम् अस्ति। रसस्य द्वौ भेदौ खलनि आलम्बन विभाव उद्दीपन विभाव। आलम्बन आलम्बन नायकादिस् तमालम्ब्य रसोद्गमा। नायक नायिकाः यत्र मिलित्वा यदा वार्तालापं करिष्यन्ति तेषां मध्ये वार्तालापस्य यद् अनुभवो भवति तदेव आलम्बन विभाव भवति। उद्दीपन विभावास्ते रसमुद्दीपयन्ति, तत् यत् रस उत्पत्ति भवति तस्य नाम उद्दीपना अस्ति। श्रृंगार इत्युक्ते मेकअप, रोमांस अपि भवति। श्रृंगार इत्युक्ते संस्कृत भाषायाम् अन्य अस्ति मेकअप फजफजप अखोइना लैतेन गुम्बा हापगा चप्पा अदुगा मेकअप तौरगा चप्पा असिसु श्रृंगार कौवे श्रृंगारः। परन्तु अत्र अस्ति रोमांस। नायकः नायिका सह वार्तां करोति, तस्य प्रेम आलाप भवति, वार्तालापं भवति, तस्य नाम अस्ति श्रृंगार। श्रृंगार अपि विविधा अस्ति। एकः अस्ति सम्भोग श्रृंगारः, एकः अस्ति विप्रलम्बः। अत्र एकत्र नायकः अपि अस्ति, पुरुषः अपि अस्ति, महिला अपि अस्ति। द्वयोः प्रेमस्य यदि वार्तालापं भवति तद् अस्ति सम्भोग श्रृंगार। परन्तु नायकः दूरे अस्ति, नायिका गृहे अस्ति, तद्विषये यदा पत्राचारद्वारा अथवा फोन् द्वारा यदा वार्तां भवति तद् विप्रलम्ब श्रृंगार रस इति भवति। तस्य स्थायीभाव रति अस्ति। द्वितीय अस्ति हास्यरस, जोक्स्, हास्य। तृतीय करुण। कोऽपि गृहे घटना भवति अथवा केनापि कस्यापि मृत्युः भवति, तस्मिन् समये जनाः रुदन्ति। मिगी अवावमतं थोक्ली बरसे करुण रस। रौद्र सावरग थोपा असी से रौद्र रस। वीर रस, वीर युद्धे एकमपि आगच्छति अन्यपि आगच्छति, द्वयोर्मध्ये यदि भीषणं युद्धं भवति तत्र वीररस लान्तोबा वीररस थौनाफबा। तस्य स्थायीभावः अस्ति उत्साह, भयानक, भीति भवति। कोऽपि आगच्छति अत्र एकं किमपि शस्त्रं स्वीकृत्य आगच्छति, कोलायपारगा मलाय अदूरगा इन कीबा फावबा मसी से कई कौवे भयानक रस। भीति, भय, विभत्स, अमोत्प मयाम लैरगा कनो तौबसे भयानक। अद्भुत, angakpa फावा su udaba potse uraganda awa umingda angakpa फावा से भाई अद्भुत कवि शांता लाइगी पूजा तौबा लाइनिंगबा भक्ति तौबा मसीन चिंबसे शांत रस कवि। एतदेव रसस्य विषये अहं किञ्चित् अधिकं न वदामि, मम शास्त्रे अपि सम्यक् नास्ति, अतः मम रसविषये